श्री गणेशाय नमः। अथ श्री महाकालकवचम्। श्रीभैरव उवाच। अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकम् मूलमन्त्रस्वरूपं च विश्वमङ्गलकाविधम् सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्यात् गुह्य परमं मूलविद्यामयं ध्रुवम् परमार्थप्रदं नित्यं भोगमोक्षे कारणम् महाभयहरं देवी महेश्वरप्रदं शिवे। कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं महाकालस्य देवता कूर्चबीजं पराशक्तिस्तारं कीलकमीरितम् धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितम् खड्वाङ्गचर्मधरं देवं वरदाभयपाणिकम् शूलहस्तं च खड्वाङ्गं धारिणं मन्त्रनायकम् पिनाकहस्तं देवेशां तोमरं बिभ्रतं विभुम् प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम्। ॐ ह्रः शिरः पातु मे काला ललाटे ह्रीं सदा मम ह्रङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकां कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ शब्दे मम ह्रीङ्कारं हृदयं पातु ह्रं मे व्याधुदरं सदा ह्रीं नाभि पातु सततं देवी ह्रीङ्काररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके। कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकाम् शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि। महाकालः पश्चिमे व्याद्दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वी संहारभैरवः दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति सशास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमवाप्नुयात्। मन्त्रेण म्रियते योगी रक्षेत् कवचं तथा त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयो अष्टकरे तस्य महेश इव चापरः रूपेण समरतुल्यष्टो कामिनीनां प्रियो भवेत्। तस्मादेतत्सु कवचं न देयं यस्य कस्यचित् भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति शिष्येभ्यो वशी तस्य जगद्भवेत्। गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितम् रवो भूर्जे लिखद्वर्मा स्वयंभुः कुसुमस्त्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहु प्राप्नुयात् परमां गतिम्। धनकामो लभे वित्तं पुत्रकामो लभे प्रजाम् सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत्। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्री विश्वकवचं नाम कवचं न प्रकाशयेत्। रहस्यादिरहस्यं च गोपनीयं सयोनिवत्। श्रीभैरव उवाच। अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकम् मूलमन्त्रस्वरूपं च विश्वमङ्गलकाविधम् सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्यात् गुह्य परमं मूलविद्यामयं ध्रुवम् परमार्थप्रदं नित्यं भोगमोक्षे कारणं महाभयहरं देवी महेश्वरप्रदं शिवे। कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं महाकालस्य देवता। कूर्चबीजं पराशक्तिस्तारं कीलकमीरितम् धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितं खड्वाङ्गचर्मधरं देवं वरदाभयपाणिकं शूलहस्तं च खड्वाङ्गं धारिणं मन्त्रनायकं पिनाकहस्तं देवेशां तोमरं बिभ्रतं विभुम् प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम्। ॐ ह्रः शिरः पातु मे काला ललाटे ह्रीं सदा मम ह्रङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ शब्देनशौ मम ह्रीङ्कारं हृदयं पातु ह्रं मे व्यादुदरं सदा ह्रीं नाभि पातु सततं देवी ह्रीङ्काररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके। कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकाम्। शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि। महाकालः पश्चिमे व्याद्दक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वी संहार भैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति। सशास्त्रज्ञानमवाप्नोति सोचिरान् मृत्युमवाप्नुयात्। मन्त्रेण म्रियते योगी रक्षेत् कवचं तथा। त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयो अष्टकरे तस्य महेश इव चापरः। रूपेण समरतुल्यष्टो कामिनीनां प्रियो भवेत्। तस्मादेतत्सु कवचं न देयं यस्य कस्यचित्। भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति शिष्येभ्यो वशी तस्य जगद्भवेत्। गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितम्। रवो भूर्जे लिखद्वर्मा स्वयंभुः कुसुमस्त्रजा। कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा। धारयन्मूर्ध्नि वा बाहु प्राप्नुयात् परमां गतिम्। धनकामो लभे वित्तं पुत्रकामो लभे प्रजाम्। सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत्। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वकवचं नाम कवचं न प्रकाशयेत्। रहस्यादिरहस्यं च गोपनीयं सयोनिवत्। श्रीभैरव उवाच। अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकम् मूलमन्त्रस्वरूपं च विश्वमङ्गलकाविधम् सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्यात् गुह्य परमं मूलविद्यामयं ध्रुवम् परमार्थप्रदं नित्यं भोगमोक्षे कारणं महाभयहरं देवी महेश्वरप्रदं शिवे। कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं महाकालस्य देवता। कूर्चबीजं पराशक्तिस्तारं कीलकमीरितम् धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितम् खड्वाङ्गचर्मधरं देवं वरदाभयपाणिकम् शूलहस्तं च खड्वाङ्गं धारिणं मन्त्रनायकम् पिनाकहस्तं देवेशां तोमरं बिभ्रतं विभुम् प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम्। ॐ ह्रः शिरः पातु मे काला ललाटे ह्रीं सदा मम ह्रङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी ह्रीं कारकां कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम महाकालः सदा पातु भुजौ शब्दीनशौ मम ह्रीङ्कारं हृदयं पातु ह्रं मे व्याधुदरं सदा ह्रीं नाभि पातु सततं देवी ह्रीङ्काररूपिणी अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके। कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्वह्निश्च मां पातु देवदत्तस्य भैरवः नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकाम् शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि। महाकालः पश्चिमे व्याद्दक्षिणे देवदत्तकः भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः उदीच्यामूर्ध्वगः पातु पूर्वी संहारभैरवः दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति सशास्त्रज्ञानमवाप्नोति सोऽचिरान् मृत्युमवाप्नुयात्। मन्त्रेण म्रियते योगी रक्षेत् कवचं तथा त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयो अष्टकरे तस्य महेश इव चापरः। रूपेण समरतुल्यष्टो कामिनीनां प्रियो भवेत्। तस्मादेतत्सुकवचं न देयं यस्य कस्यचित्। भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति शिष्येभ्यो वशी तस्य जगद्भवेत्। गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितम्। रवो भूर्जे लिखद्वर्मा स्वयंभुः कुसुमस्त्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहु प्राप्नुयात् परमां गतिम्। धनकामो लभे वित्तां पुत्रकामो लभे प्रजाम्। सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत्। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वकवचं नाम कवचं न प्रकाशयेत्। रहस्यादिरहस्यं च गोपनीयं स योनिवत्। श्रीभैरव उवाच। अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकम् मूलमन्त्रस्वरूपं च विश्वमङ्गलकाविधम्। सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्यात् गुह्य परमं मूलविद्यामयं ध्रुवम्। परमार्थप्रदं नित्यं भोगमोक्षे कारणं महाभयहरं देवी महेश्वरप्रदं शिवे। कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः। अनुष्टुप् छन्द इत्युक्तं महाकालस्य देवता। कूर्चबीजं पराशक्तिस्तारं कीलकमीरितम्। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितम्। खड्वाङ्गचर्मधरं देवं वरदाभयपाणिकम् शूलहस्तं च खड्वाङ्गं धारिणं मन्त्रनायकम्। पिनाकहस्तं देवेशां तोमरं बिभ्रतं विभुम्। प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम्। ॐ ह्रः शिरः पातु मे काला ललाटे ह्रीं सदा मम। ह्रङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी। ह्रीं कारकां कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ शब्दीनशौ मम। ह्रीङ्कारं हृदयं पातु ह्रं मे व्याधुदरं सदा। ह्रीं नाभि पातु सततं देवी ह्रीङ्काररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके। कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकाम्। शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि। महाकालः पश्चिमे व्याद्दक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वी संहार भैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति। सशास्त्रज्ञानमवाप्नोति सोऽचिरान् मृत्युमवाप्नुयात्। मन्त्रेण म्रियते योगी रक्षेत् कवचं तथा। त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती। सिद्धयो अष्टोकरे तस्य महेश इव चापरः। रूपेण समरतुल्यष्टो कामिनीनां प्रियो भवेत्। तस्मादेतत्सुकवचं न देयं यस्य कस्यचित्। भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति शिष्येभ्यो वशी तस्य जगद्भवेत्। गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितम्। रवो भूर्जे लिखद्वर्मा स्वयंभुः कुसुमस्त्रजा। कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा। धारयन्मूर्धिन वा बाहु प्राप्नुयात् परमां गतिम्। धनकामो लभे वित्तं पुत्रकामो लभे प्रजाम्। सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत्। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वकवचं नाम कवचं न प्रकाशयेत्। रहस्यादिरहस्यं च गोपनीयं स योनिवत्। श्रीभैरव उवाच। अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकम् मूलमन्त्रस्वरूपं च विश्वमङ्गलकाविधम्। सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्यात् गुह्य परमं मूलविद्यामयं ध्रुवम्। परमार्थप्रदं नित्यं भोगमोक्षे कारणं महाभयहरं देवी महेश्वरप्रदं शिवे। कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं महाकालस्य देवता। कूर्चबीजं पराशक्तिस्तारं कीलकमीरितम्। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितम्। खड्वाङ्गचर्मधरं देवं वरदाभयपाणिकम् शूलहस्तं च खड्वाङ्गं धारिणं मन्त्रनायकम्। पिनाकहस्तं देवेशां तोमरं बिभ्रतं विभुम्। प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम्। ॐ ह्रः शिरः पातु मे काला ललाटे ह्रीं सदा मम। ह्रङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी। ह्रीं कारकां कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ शब्दे मम। ह्रीङ्कारं हृदयं पातु ह्रं मे व्याधुदरं सदा। ह्रीं नाभि पातु सततं देवी ह्रीङ्काररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके। कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकाम्। शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि। महाकालः पश्चिमे व्याद्दक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वी संहारभैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति। सशास्त्रज्ञानमाप्नोति सोऽचिरान् मृत्युमवाप्नुयात्। मन्त्रेण म्रियते योगी रक्षेत् कवचं तथा। त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयो अष्टकरे तस्य महेश इव चापरः। रूपेण समरतुल्यष्टो कामिनीनां प्रियो भवेत्। तस्मादेतत्सुकवचं न देयं यस्य कस्यचित्। भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति शिष्येभ्यो वशी तस्य जगद्भवेत्। गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितम्। रवो भूर्जे लिखद्वर्मा स्वयंभुः कुसुमस्त्रजा। कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्धिन वा बाहु प्राप्नुयात् परमां गतिम्। धनकामो लभे वित्तं पुत्रकामो लभे प्रजाम्। सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत्। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वकवचं नाम कवचं न प्रकाशयेत्। रहस्यादिरहस्यं च गोपनीयं स योनिवत्। श्रीभैरव उवाच। अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकम् मूलमन्त्रस्वरूपं च विश्वमङ्गलकाविधम्। सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्यात् गुह्य परमं मूलविद्यामयं ध्रुवम्। परमार्थप्रदं नित्यं भोगमोक्षे कारणं महाभयहरं देवी महेश्वरप्रदं शिवे। कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं महाकालस्य देवता। कूर्चबीजं पराशक्तिस्तारं कीलकमीरितम्। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितम्। खड्वाङ्गचर्मधरं देवं वरदाभयपाणिकम् शूलहस्तं च खड्वाङ्गं धारिणं मन्त्रनायकम्। पिनाकहस्तं देवेशां तोमरं बिभ्रतं विभुम्। प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम्। ॐ ह्रः शिरः पातु मे काला ललाटे ह्रीं सदा मम। ह्रङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी। ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ शब्दीनशौ मम। ह्रीङ्कारं हृदयं पातु ह्रं मे व्याधुदरं सदा। ह्रीं नाभि पातु सततं देवी ह्रीङ्काररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके। कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकाम्। शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि। महाकालः पश्चिमे व्याद्दक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वी संहारभैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति। सशास्त्रज्ञानमाप्नोति सोऽचिरान्मृत्युमवाप्नुयात्। मन्त्रेण म्रियते योगी रक्षेत् कवचं तथा। त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती। सिद्धयो अष्टकरे तस्य महेश इव चापरः। रूपेण समरतुल्यष्टो कामिनीनां प्रियो भवेत्। तस्मादेतत् सुकवचं न देयं यस्य कस्यचित्। भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति शिष्येभ्यो वशी तस्य जगद्भवेत्। गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितम्। रवो भूर्जे लिखद्वर्मा स्वयंभुः कुसुमस्त्रजा। कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा। धारयन्मूर्धिन वा बाहु प्राप्नुयात् परमां गतिम्। धनकामो लभे वित्तं पुत्रकामो लभे प्रजाम्। सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत्। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वकवचं नाम कवचं न प्रकाशयेत्। रहस्यादिरहस्यं च गोपनीयं स योनिवत्। श्रीभैरव उवाच। अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकम् मूलमन्त्रस्वरूपं च विश्वमङ्गलकाविधम्। सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्यात् गुह्यपरमं मूलविद्यामयं ध्रुवम्। परमार्थप्रदं नित्यं भोगमोक्षे कारणं महाभयहरं देवी महेश्वरप्रदं शिवे। कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः। अनुष्टुप् छन्द इत्युक्तं महाकालस्य देवता। कूर्चबीजं पराशक्तिस्तारं कीलकमीरितम्। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितम्। खड्वाङ्गचर्मधरं देवं वरदाभयपाणिकम्। शूलहस्तं च खड्वाङ्गं धारिणं मन्त्रनायकम्। पिनाकहस्तं देवेशां तोमरं बिभ्रतं विभुम्। प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम्। ॐ ह्रः शिरः पातु मे काला ललाटे ह्रीं सदा मम। ह्रङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी। ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ शब्बीनशौ मम। ह्रीङ्कारं हृदयं पातु ह्रं मे व्यादुदरं सदा। ह्रीं नाभि पातु सततं देवी ह्रीङ्काररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके। कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकाम्। शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि। महाकालः पश्चिमे व्याद्दक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वी संहारभैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति। सशास्त्रज्ञानमवाप्नोति सोऽचिरान् मृत्युमवाप्नुयात्। मन्त्रेण म्रियते योगी रक्षेत् कवचं तथा। त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती। सिद्धयो अष्टकरे तस्य महेश इव चापरः। रूपेण समरतुल्यष्टो कामिनीनां प्रियो भवेत्। तस्मादेतत्सुकवचं न देयं यस्य कस्यचित्। भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति शिष्येभ्यो वशी तस्य जगद्भवेत्। गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितम्। रवो भूर्जे लिखद्वर्मा स्वयंभुः कुसुमस्त्रजा कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा धारयन्मूर्ध्नि वा बाहु प्राप्नुयात् परमां गतिम्। धनकामो लभे वित्तं पुत्रकामो लभे प्रजाम्। सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत्। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वकवचं नाम कवचं न प्रकाशयेत्। रहस्यादिरहस्यं च गोपनीयं सयोनिवत्। श्रीभैरव उवाच। अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकम् मूलमन्त्रस्वरूपं च विश्वमङ्गलकाविधम्। सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती गुह्यात् गुह्यपरमं मूलविद्यामयं ध्रुवम्। परमार्थप्रदं नित्यं भोगमोक्षे कारणं महाभयहरं देवी महेश्वरप्रदं शिवे। कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः अनुष्टुप् छन्द इत्युक्तं महाकालस्य देवता। कूर्चबीजं पराशक्तिस्तारं कीलकमीरितम्। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। श्यामवर्णं महाकायं महाकालं त्रिलोचनं नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितम्। खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकम् शूलहस्तं च खट्वाङ्गं धारिणं मन्त्रनायकम्। पिनाकहस्तं देवेशां तोमरं बिभ्रतं विभुम्। प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम्। ॐ ह्रः शिरः पातु मे काला ललाटे ह्रीं सदा मम। ह्रङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी। ह्रीं कारकं कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ शब्दीनशौ मम। ह्रीङ्कारं हृदयं पातु ह्रं मे व्याधुदरं सदा। ह्रीं नाभि पातु सततं देवी ह्रीङ्काररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके। कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकाम्। शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि। महाकालः पश्चिमे व्याद्दक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वी संहारभैरवः। दिगम्बरः श्मशानस्थः पातु दिक्षु विदिक्षु च। शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति। सशास्त्रज्ञानमाप्नोति सोऽचिरान्मृत्युमवाप्नुयात्। मन्त्रेण म्रियते योगी रक्षेत् कवचं तथा। त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती सिद्धयो अष्टकरे तस्य महेश इव चापरः। रूपेण समरतुल्यष्टो कामिनीनां प्रियो भवेत्। तस्मादेतत्सुकवचं न देयं यस्य कस्यचित्। भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति शिष्योभ्यो वशी तस जगद्भवेत्। गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितम्। रवो भूर्जे लिखद्वर्मा स्वयंभुः कुसुमस्त्रजा। कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा। धारयन्मूर्धिन वा बाहु प्राप्नुयात् परमां गतिम्। धनकामो लभे वित्तं पुत्रकामो लभे प्रजाम्। सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत्। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वकवचं नाम कवचं न प्रकाशयेत्। रहस्यादिरहस्यं च गोपनीयं सयोनिवत्। श्रीभैरव उवाच। अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकम्। मूलमन्त्रस्वरूपं च विश्वमङ्गलकाविधम्। सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती। गुह्यात् गुह्य परमं मूलविद्यामयं ध्रुवम्। परमार्थप्रदं नित्यं भोगमोक्षे कारणं। महाभयहरं देवी महेश्वरप्रदं शिवे। कवचस्यास्य देवेशी ऋषिर्भैरव ईरितः। अनुष्टुप् छन्द इत्युक्तं महाकालस्य देवता। कूर्चबीजं पराशक्तिस्तारं कीलकमीरितम्। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। श्यामवर्णं महाकायं महाकालं त्रिलोचनं। नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितम्। खड्वाङ्गचर्मधरं देवं वरदाभयपाणिकम्। शूलहस्तं च खड्वाङ्गं धारिणं मन्त्रनायकम्। पिनाकहस्तं देवेशां तोमरं बिभ्रतं विभुम्। प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम्। ॐ ह्रः शिरः पातु मे काला ललाटे ह्रीं सदा मम। ह्रङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी। ह्रीं कारकां कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ शब्देनशौ मम। ह्रीङ्कारं हृदयं पातु ह्रं मे व्याधुदरं सदा। ह्रीं नाभि पातु सततं देवी ह्रीङ्काररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके। कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिसुरक्षतु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकाम्। शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि। महाकालः पश्चिमे व्याद्दक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वी संहार भैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति। सशास्त्रज्ञानमाप्नोति सोचिरान् मृत्युमवाप्नुयात्। मन्त्रेण म्रियते योगी रक्षेत् कवचं तथा। त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती। सिद्धयो अष्टकरे तस्य महेश इव चापरः। रूपेण समरतुल्यष्टो कामिनीनां प्रियो भवेत्। तस्मादेतत्सुकवचं न देयं यस्य कस्यचित्। भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति शिष्योभ्यो वश्येत स जगद्भवेत्। गुह्याद्गुह्यतरं गुह्यं महारुद्रेण भासितम्। रवो भूर्जे लिखद्वर्मा स्वयंभुः कुसुमस्त्रजा। कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा। धारयन्मूर्ध्नि वा बाहु प्राप्नुयात् परमां गतिम्। धनकामो लभे वित्तं पुत्रकामो लभे प्रजाम्। सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत्। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वकवचं नाम कवचं न प्रकाशयेत्। रहस्यादिरहस्यं च गोपनीयं स योनिवत्। श्रीभैरव उवाच। अथ वक्ष्यामि देवेशि कवचं मन्त्रगर्भकम्। मूलमन्त्रस्वरूपं च विश्वमङ्गलकाविधम्। सर्वसम्पत्प्रदं चैव महाकालस्य पार्वती। गुह्यात् गुह्य परमं मूलविद्यामयं ध्रुवम्। परमार्थप्रदं नित्यं भोगमोक्षे कारणं। महाभयहरं देवी महेश्वरप्रदं शिवे। कवचस्यास्य देवेशि ऋषिर्भैरव ईरितः। अनुष्टुप् छन्द इत्युक्तं महाकालस्य देवता। कूर्चबीजं पराशक्तिस्तारं कीलकमीरितम्। धर्मार्थकाममोक्षार्थे विनियोगः प्रकीर्तितः। श्यामवर्णं महाकायं महाकालं त्रिलोचनं। नीलकण्ठं स्वतेजस्कं नेत्रत्रयविभूषितम्। खट्वाङ्गचर्मधरं देवं वरदाभयपाणिकम्। शूलहस्तं च खट्वाङ्गं धारिणं मन्त्रनायकम्। पिनाकहस्तं देवेशां तोमरं बिभ्रतं विभुम्। प्रातः पठेत् सहस्रं वै भैरवं तु सदा स्मरेत्। एवं विधेन ध्यानेन मनसा चिन्तयेद्विभुम्। ॐ ह्रः शिरः पातु मे काला ललाटे ह्रीं सदा मम। ह्रङ्कारकं प्रतीच्यां मे बीजद्वयस्वरूपिणी। ह्रीं पातु लोचनद्वन्द्वं मुखं ह्रीं बीजरूपिणी। ह्रीं कारकां कण्ठदेशे ह्रीं पातु स्कन्धयोर्मम। महाकालः सदा पातु भुजौ शब्दीनशौ मम। ह्रीङ्कारं हृदयं पातु ह्रं मे व्याधुदरं सदा। ह्रीं नाभि पातु सततं देवी ह्रीङ्काररूपिणी। अव्यान्मे लिङ्गदेशं च ह्रीं रक्षेद्गुह्यदेशके। कूर्चयुग्मं पातु पादौ स्वाहा पादतलं मम। श्रीषोडशाक्षरः पातु सर्वाङ्गे मम सर्वदा। अन्तर्वह्निश्च मां पातु देवदत्तश्च भैरवः। नगलिङ्गामृतप्रीतः सर्वसन्धिषु रक्षतु। महोग्रो मां सदा पातु ममेन्द्रियसमूहकाम्। शिवो ममेन्द्रियार्थेषु रक्षयेद्दक्षिणेष्वपि। महाकालः पश्चिमे व्याद्दक्षिणे देवदत्तकः। भगलिङ्गामृतं प्रीतो भगलिङ्गस्वरूपकः। उदीच्यामूर्ध्वगः पातु पूर्वी संहार भैरवः। दिगम्बरः शमशानस्थः पातु दिक्षु विदिक्षु च। शतलक्षं प्रजप्तोऽपि तस्य मन्त्रं न सिद्ध्यति। सशास्त्रज्ञानमवाप्नोति सोऽचिरान् मृत्युमवाप्नुयात्। मन्त्रेण म्रियते योगी रक्षेत् कवचं तथा। त्रिसन्ध्यं पठनादस्य कवचस्य तु पार्वती। सिद्धयो अष्टोकरे तस्य महेश इव चापरः। रूपेण समरतुल्यष्टो कामिनीनां प्रियो भवेत्। तस्मादेतत् सुकवचं न देयं यस्य कस्यचित्। भक्तियुक्ताय शान्ताय दानशीलाय धीमते। यो ददाति शिष्येभ्यो वशी तस्य जगद्भवेत्। गुह्याद् गुह्यतरं गुह्यं महारुद्रेण भासितम्। रवो भूर्जे लिखद्वर्मा स्वयंभुः कुसुमस्त्रजा। कुङ्कुमेनाष्टगन्धेन रक्तेन निजरेतसा। धारयन्मूर्धिन वा बाहु प्राप्नुयात् परमां गतिम्। धनकामो लभे वित्तं पुत्रकामो लभे प्रजाम्। सर्वान् रिपून् रणे जित्वा कल्याणी गृहमाविशेत्। यस्य कण्ठगतं तस्य करस्थाः सर्वसिद्धयः। श्रीविश्वकवचं नाम कवचं न प्रकाशयेत्। रहस्यादिरहस्यं च गोपनीयं स योनिवत्।